अद्य वयं संस्कृतेन समयकथनं कथं करणीयं तद्विषये विवेचनं कुर्मः। समयः प्रष्टव्यः भवति चेत् प्रश्नः भवेत् कः समयः इति। कति वादनम् इत्येषः प्रश्नः यः सर्वत्र श्रूयते तादृशः प्रश्नः असमीचीनः। तस्य स्थाने कः समयः इत्येव प्रष्टव्यम्। समये पृष्टे सति वयं पूर्णतासिकानां कथनम् एवं प्रकारेण कुर्मः। कः समयः एकवादनम् द्विवादनम् त्रिवादनम् कः समयः चतुर्वादनम् पञ्चवादनम् षड्वादनम् कः समयः सप्तवादनम् अष्टवादनम् नववादनम् कः समयः दशवादनम् एकादशवादनम् द्वादशवादनम्। एवं रीत्या पूर्णतासिकानां कथनं करणीयम्। इदानीं पञ्चदशनिमेषाणाम् अन्तरेण समयस्य कथनं कथं करणीयं तत्पश्यामः। अस्माकं गृहे या भित्तिघटिः अस्ति सा प्रायः वर्तुलाकारा विद्यते। तस्याः वर्तुलस्य चत्वारः भागाः क्रियन्ते। प्रत्येकं भागस्य कृते पादः इति नाम अस्ति। तर्हि घट्याः प्रथमः पादः, द्वितीयः पादः, तृतीयः पादः, चतुर्थः पादः एवं चत्वारः पादाः सन्ति। पूर्णतासिकायाः अनन्तरम् एकः पादः अतीतः भवति, नाम पञ्चदशनिमेषाः अतीताः भवन्ति, तर्हि तस्य उल्लेखः सपाद इति शब्देन क्रियते। यथा सपाद एकवादनम्, सपाद द्विवादनम्, सपाद त्रिवादनम्। पूर्णतासिकायाः अनन्तरं त्रिंशत् निमेषाः अतीताः सन्ति अथवा पादद्वयम् अतीतं भवति, तदा वयं तस्य निर्देशं सार्ध इति शब्देन कुर्मः। यथा सार्ध एकवादनं, सार्ध द्विवादनं, सार्ध त्रिवादनं। पूर्णतासिकायाः अनन्तरं पादत्रयम् अतीतं भवति, नाम पञ्चचत्वारिंशत् निमेषाः गताः भवन्ति, तदा अग्रिमपूर्णतासिकायाः कृते एकः पादः अवशिष्यते, नाम पञ्चदशनिमेषाः अवशिष्टाः भवन्ति। तस्य उल्लेखः पादोन इति शब्देन क्रियते। यथा पादोन द्विवादनं, पादोन त्रिवादनं, पादोन चतुर्वादनं। तत्र पाद तथा च ऊन एवं प्रकारेण शब्दद्वयम् अस्ति। ऊनशब्देन अवशिष्टं यत् तस्य निर्देशः क्रियते। पाद तथा ऊन एतयोः सन्धिः भवति पादोन इति। तदेव पुनरेकवारं वयं पश्यामः। सपाद एकवादनं, सार्ध एकवादनं, पादोन द्विवादनम्। इदानीं पञ्चनिमेषाणाम् अन्तरेण समयकथनं कुर्मः। उदाहरणार्थम् एकवादनात् अनन्तरं
पञ्चनिमेषाः अतीताः तर्हि तस्य कथनं पञ्चाधिक एकवादनम् एवं भवति। दशनिमेषाः अतीताः चेत् दशाधिक एकवादनम् एवं वदामः। पञ्चदशनिमेषाः गताः सन्ति चेत् यथापूर्वं सपाद एकवादनम्। विंशतिनिमेषाः अतीताः चेत् विंशत्यधिक एकवादनम्। अनन्तरं पञ्चविंशत्यधिक एकवादनम्, सार्ध एकवादनम्, पञ्चत्रिंशदधिक एकवादनम्, चत्वारिंशदधिक एकवादनम्, पादोन द्विवादनम्, दशोन द्विवादनम्, पञ्चोन द्विवादनम्, अनन्तरं द्विवादनम्। द्विवादनात् अनन्तरं पञ्चाधिकद्विवादनम्, दशाधिकद्विवादनम्, सपादद्विवादनम्, विंशत्यधिकद्विवादनम्, पञ्चविंशत्यधिकद्विवादनम्, सार्धद्विवादनम्, पञ्चत्रिंशदधिकद्विवादनम्, चत्वारिंशदधिकद्विवादनम्, पादोनत्रिवादनम्, दशोनत्रिवादनम्, पञ्चोनत्रिवादनम्, अन्ते त्रिवादनम्। एवं प्रकारेण समयस्य कथनं भवेत्। अत्र एकः विशिष्टः अंशः अवधेयः अस्ति, तन्नाम सन्धिकरणम्। पञ्च अथवा दशशब्दात् अनन्तरम् अधिकशब्दः अस्ति चेत् उभयोः मेलनेन पञ्चाधिक अथवा दशाधिक एवं सन्धिः भवति। पञ्च अथवा दशशब्दस्य अन्ते यः अकारः अस्ति तथा च अधिकशब्दस्य आदौ यः अकारः अस्ति उभयोः अकारयोः मेलनेन आकारः उत्पन्नः भवति। तेन दशाधिक पञ्चाधिक एवम् उल्लेखः क्रियते। यदा विंशतिशब्दात् अनन्तरम् अधिकशब्दस्य योजनं कुर्मः तदा विंशतिशब्दस्य अन्ते विद्यमानः यः इकारः तस्य स्थाने य इति व्यञ्जनम् आगच्छति। तस्य अधिकशब्दस्य आदौ विद्यमानेन अकारेण सह यदा सन्धिः भवति तदा विंशत्यधिक एवं प्रकारेण शब्दः उत्पन्नः भवति। अतः विंशत्यधिक एकवादनं, विंशत्यधिकद्विवादनं, पञ्चविंशत्यधिक एकवादनम् एवं प्रकारेण वयं वदामः। पञ्चत्रिंशत् इति शब्दात् अनन्तरम् अधिकशब्दः यदा आगच्छति तदा पञ्चत्रिंशत् शब्दस्य अन्ते विद्यमानः यः तकारः नाम त इति व्यञ्जनं तस्य स्थाने द इति व्यञ्जनम् आगच्छति। द इति व्यञ्जनस्य अधिकशब्दस्य आदौ विद्यमानेन अकारेण सह मेलनं भूत्वा पञ्चत्रिंशदधिक एवं प्रकारेण सन्धिः भवति। अतः पञ्चत्रिंशदधिक एकवादनं, चत्वारिंशदधिक एकवादनम् एवं प्रकारेण समयकथनं भवति। समयबोधस्य विषये अन्यः महत्त्वपूर्णः अंशः अस्ति, तन्नाम दिनचर्यायाः कथनम्। दिनचर्याकथने एकं परिवर्तनम् अपेक्षितम् अस्ति। यत्र वयम् एकवादनं द्विवादनम् एवं वदामः स्म तस्य स्थाने एकवादने द्विवादने एवं वक्तव्यं भवति। यथा रमेशः पञ्चवादने उत्तिष्ठति, रमेशः सपादपञ्चवादने दन्तधावनं करोति।
रमेशः सार्धपञ्चवादने व्यायामं करोति। रमेशः षड्वादने स्नानं करोति। रमेशः सप्तवादने प्रातराशं करोति। रमेशः अष्टवादने अध्ययनं करोति। रमेशः एकादशवादने पाठशालां गच्छति। रमेशः पञ्चवादने शालातः गृहं आगच्छति। रमेशः षड्वादने क्रीडाङ्गणे क्रीडति। रमेशः अष्टवादने भोजनं करोति। रमेशः नववादने दूरदर्शनं पश्यति। रमेशः दशवादने निद्रां करोति। अनया रीत्या कस्यापि जनस्य दिनचर्यां वयं कथयितुं शक्नुमः। अनन्तरं स्वस्य दिनचर्या कथं कथनीया तद्द्रष्टव्यम्। स्वस्य दिनचर्या कथने एकं परिवर्तनम् अपेक्षते। यत्र वयं करोति, गच्छति एवं रीत्या क्रियापदानाम् उपयोगं कुर्मः स्म, तस्य स्थाने करोमि, गच्छामि एवं क्रियापदयोजनं भवति। यथा रमेशः प्रातराशं करोति, तस्य स्थाने वदामः अहं प्रातराशं करोमि। रमेशः पाठशालां गच्छति, तस्य स्थाने अहं पाठशालां गच्छामि। अनया रीत्या स्वस्य दिनचर्यायाः कथनम् एवं भवेत्। अहं पञ्चवादने उत्तिष्ठामि। अहं सपादपञ्चवादने दन्तधावनं करोमि। अहं षड्वादने व्यायामं करोमि। अहं सप्तवादने स्नानं करोमि। अहं अष्टवादने प्रातराशं करोमि। अहं सार्ध अष्टवादने अध्ययनं करोमि। अहं एकादशवादने पाठशालां गच्छामि। अहं पञ्चवादने शालातः गृहम् आगच्छामि। अहं नववादने दूरदर्शनं पश्यामि। अहं दशवादने निद्रामि। एतेन एव क्रमेण येन सह वयं सम्भाषणं कुर्मः, तस्यापि दिनचर्याकथनं वयं कर्तुं शक्नुमः। तस्य कृते करोति इत्यस्य स्थाने करोषि, गच्छति इत्यस्य स्थाने गच्छसि एवं रीत्या क्रियापदस्य योजना भवेत्। यथा रमेशः प्रातराशं करोति, तस्य स्थाने त्वं प्रातराशं करोषि। रमेशः पाठशालां गच्छति, इत्यस्य स्थाने त्वं पाठशालां गच्छसि एवं वाक्यस्य रचना भवति। त्वं पञ्चवादने उत्तिष्ठसि। त्वं सपादपञ्चवादने दन्तधावनं करोषि। त्वं षड्वादने व्यायामं करोषि। त्वं सप्तवादने स्नानं करोषि। त्वं अष्टवादने प्रातराशं करोषि। त्वं नववादने स्वाध्यायं करोषि। त्वं एकादशवादने पाठशालां गच्छसि। त्वं पञ्चवादने शालातः गृहम् आगच्छसि। त्वं नववादने दूरदर्शनं पश्यसि। त्वं दशवादने निद्रासि। समयकथनस्य विषये अन्यः एकः अंशः द्रष्टव्यः भवति, तन्नाम वासरकथनम्। अद्य कः वासरः,
श्वः कः वासरः इति पृष्टे सति कथम् उत्तराणि दीयन्ते तत् वयं पश्यामः। अस्यां दर्शिकायां वासरनामानि तथा च दिनानां कृते अद्य श्वः इत्यादयः याः संज्ञाः ताः दर्शिताः। अद्य कः वासरः? तर्हि उत्तरम् अस्ति अद्य मङ्गलवासरः। ततः अग्रे भविष्यत्काले गच्छामः तर्हि श्वः, परश्वः, प्रपरश्वः एवं प्रकारेण संज्ञाः भवन्ति। अद्य कः वासरः? अद्य मङ्गलवासरः। श्वः कः वासरः? श्वः बुधवासरः। परश्वः कः वासरः? परश्वः गुरुवासरः। प्रपरश्वः कः वासरः? प्रपरश्वः शुक्रवासरः। इदानीं पृष्ठतः नाम भूतकाले गच्छामः चेत् ह्यः, परह्यः, प्रपरह्यः एवं क्रमेण दिननामानि सन्ति। अद्य कः वासरः? अद्य मङ्गलवासरः। ह्यः कः वासरः? ह्यः सोमवासरः। परह्यः कः वासरः? परह्यः रविवासरः। प्रपरह्यः कः वासरः? प्रपरह्यः शनिवासरः। सामान्यतः वयम् अद्य कः वासरः, श्वः कः वासरः एवं प्रकारेण प्रश्नान् पृच्छामः। तथापि वासरनामानि गृहीत्वापि प्रश्नाः कर्तुं शक्यन्ते। अद्य कः वासरः? अद्य मङ्गलवासरः। श्वः कः वासरः? श्वः बुधवासरः। गुरुवासरः कदा? परश्वः गुरुवासरः। शुक्रवासरः कदा? प्रपरश्वः शुक्रवासरः। अद्य कः वासरः? अद्य मङ्गलवासरः। ह्यः कः वासरः? ह्यः सोमवासरः। रविवासरः कदा? परह्यः रविवासरः। शनिवासरः कदा? प्रपरह्यः शनिवासरः। एतावत्पर्यन्तं घटीमध्ये यः समयः तस्य कथनं कथं करणीयं, तदनन्तरं दिनचर्यायाः कथनं कथं भवति, अनन्तरम् अन्ते वासरनाम्नां कथनं कथं भवति तत् अस्माभिः दृष्टम्। धन्यवादः।